वशीभूतं भावातीतं विघ्नरहितं सद्गुरुं प्रणमामि। अखण्डानन्दबोधाय शिष्यसन्तपहारिणे सच्चिदानन्दरूपाय तस्मै श्रीगुरवे नमः। लक्ष्मीर्मेधाधराकृष्टि गौरी दृष्टिः प्रभाकृतिः एकाभिः पारतरुभिः अष्टभिर्मां सरस्वती। सरस्वत्यै नमो नित्यं भद्रकायै नमो नमः। वेदवेदान्तवेदान्त विद्यास्तरीध्यैव च स्तरीयपदं भजभक्तियुक्ता ये भजन्ति नित्यायान्निहायं देवी जगतमीह यान्ति कहेवरेण्यं भुवायुगगनं भुवि निर्मितेन व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वसिष्ठाय नमो नमः। नमोऽस्तु ते सविशः